भगवत पूज्यपाद विरचिता सौंदर्यलहरी लक्ष्मीधर देशिक विरचिताया लक्ष्मीधराख्याया व्याख्याया सहित सुसत्यायुक्तो यदि भवति सत्प्रभवितुम् चेदेवं देवो न खलु कुशल स्पन्दितुमपि चेदेवं देवो न खलु कुशल स्पन्दितुमपि स्वत्तमाराध्यं हरिहर विरिञ्चादिवीरपि गणन्तु स्तोतु वा कथम पुण्यं प्रभवति व्याख्यानारम्भ वन्दामये मय्यासमसं लम्बी जटावरं यत्कङ्कणजडकारवश शब्दानुशासनम् शेषोक्तिभूषा कणचरण चण ग्रन्थसौगन्धजिगिरा नोक्ति प्रौढी लीला गुरु गुरुतरगी गुरुबुम्ब शुभ शुभं दीर्मा निशङ्का संकक्तो पशुपति मत निर्वाहका सांख्य संख्या श्रीलोललक्ष्मीधर विबोधमणि भाति वाचां निगुम्ब सोऽहं लक्ष्मीधरं प्राहटिकां लक्ष्मीधराभिधां येनां समाहितस्त्वान्ता सेवन्ता सततं बुध स्याद्देव वेलसतया पति मान्दतो वा दोषं क्वचित् क्वचित् ददाति तथापि शङ्का नैसर्गिके खलु गुणीकरण प्रवीण शक्तिस्तदा विजयते भुवि सज्जनानाम् इहं खलु शङ्कर भगवत पूज्यपादः समयमतत्तो वेदिनः समयाख्यायां चन्द्रकलां श्लोकशतेन स्तुवन्ति शिवः सर्वमङ्गलपेतः सदाशिव तत्त्वं वशं कान्तो इत्यस्माद्धातो शिवशब्दो निष्पन्नं यथोक्तम् ऋषि धातो सिंहशब्दो वशक्रान्तो शिव स्मृत वर्णव्यत्ययतं सिद्धौ कश्यपो यथा इति वशकान्तो इत्ययं धातु तु दादे अदादिश्च सङ्गृहीतं धावे वर्षते दीप्तिरर्थ दीप्ति अदादेव देवर्विष्टिरिति कामनार्थ इच्छाशक्त श्रवयातं ईश्वरस्य शिवत्वं वसति प्रकाशते स्वयं प्रकाशयति यद्वा स्वस्मिन् प्रपञ्चं प्रकाशयेति शिव यदा शीघ्रं सिंहं स्वप्ने तस्मात् धातु शिवशब्दो निष्पन्नं स्वप्नं भाति शिवतीति शिव जाड्यारहितम् अविद्या निर्मुक्तम् इत्यर्थं यद्वा स्वप्नम् अविद्यां भाति गच्छतीति शिवं कलसंबलितम् इति यावत् तस्यैव शिवशब्दवाच्येतुं वच्यते तादृशं शिवं शक्त्या जगन्निर्माणशक्त्या युक्तम् अवच्छिन्नम् अविद्या अवच्छिन्न चैतन्य शैवं ब्रह्मण जगन्निर्माणशक्तत्वात् यदि चेतं भवति शक्तः समर्थः प्रवीतुम् प्रपञ्चं निर्मातुं न चेदेवं शक्त्या युक्तो न चेदित्यर्थम् देव
पूर्वोक्त सदाशिव न खलु निषेध सम्भावनायम् स्पन्दितुमपि चलितुमपि कुशलं समर्थं निराकारस्य विभोराकाशतुल्यस्य स्पन्दना योगादिति विद्गतोऽर्थम् वाच्यर्थस्तु शिवशक्तो जायापतिज्ञानिनं जायया शक्त्या युक्तश्चेतं प्रपञ्चरूपसन्तानं निर्मातु शक्नोति तयाभियुक्तश्चेन्नं शक्नोति आगमरस्यार्थस्तु शिवशब्देन नवयोनि चक्रमध्ये चतुर्योन्यात्मकम् अर्धचक्रम् उच्यते शक्तिशब्देन अवशिष्ट पञ्चयोन्यात्मकम् अर्धचक्रम् उच्यते एवम् अर्धद्वयमिलितं नवयोन्यात्मकं चक्रं भवति एतच्चक्रादेवं जगदुत्पत्ति स्थितिलया भवन्तीति पुरस्तात् निवेदयिष्यते उक्त चतुर्भि शिवचक्रैः च शक्ति चक्रैः च पञ्चभिः शिवशक्त्यात्मकं ज्ञेये श्रीचक्रं शिवयोर्बभूव इति शिवशक्तियो मेरेनं षड्विंशं सर्वतत्त्वातीतं तत्त्वान्तरमिति पुरस्तान्निवेदयिष्यते अस्मान् मेलनादेवं जगदुत्पत्तिस्थितिलया न केवला देवेति च वक्ष्यते यथोक्तं वामकेश्वरमा तन्त्री ततो शक्त्यात्मम् परोऽपि शक्तिरहितं शक्त्या युक्तो भवेद्येपि सृष्टिस्थितिलयान् कर्तुमशक्त सशक्त एव हीति एतच्च चतुर्भिः श्रीकण्ठै इत्यादि श्लोक व्याख्यानावसरे पूर्णतः परममुपादयिष्यामि तस्मादेतो त्वं भगवतीम् आराध्याम् आराधयितुं पूजयितु मां हरिहर विरञ्चादिभिः हरिर्विष्णु हरो रुद्र विरञ्चो ब्रह्मा आदिशब्देन इन्द्रादय संगृह्यन्ते तीचोऽधिकारपुरुष प्रपञ्चात्पातिनम् तैर्नमस्कार्यत्वं प्रपञ्चजनयित्र्या भगवत्या युक्तमेव त्युक्तम् अतस्त्वाम् आराध्यम् इति न तु आरोपस्तुतिरिति ध्येयम् यदा निगमा आदिशब्देन संग्रहन्ते निगमसेव्यात्वं भगवत्या तदुरत्रं कृतीनां मूर्धान् इत्यादौ स्मर्यते वीरिञ्च शब्दाकारान्तम् अपि शब्दं कथं शब्दार्थमुपस्करोति नमस्कर्तुं प्रशब्दं कायिकं वाचिकं मानसिकं च त्रिविधं नमस्कारमहं स्तोतुं वा केवलं स्तुतिमात्रामपि व्यत्यर्थम् अकृत पुण्यं पूर्वजन्मार्जित पुण्यनिचय कृत पुण्यं तदन्यम् अकृत पुण्यं प्रभवति इष्टे शक्तम् कृतं पदयोजना ये भगवती शिवो देव शक्त्या युक्तो भवति यदि तदा प्रवेतुं शक्तम् एवं न चेतं स्पन्दितुमपि कुशलो खलु अथ हरिहर विरञ्चादिभिरपि आराध्यं त्वम् अकृता प्रणन्तु स्तोतु वा कथं भवति शनीयासुं पाशुं तव तरणपङ्केर्भवं विरिञ्चे सञ्चिन्नो निरचयति लोकानभिकलम् महत्तीनं सौरी कथमपि सहस्रेण शिरसां हर संशोचो धेनं भजति
वसितोद्दोलनविधिम् त्वनीयां सम्मतिसूक्ष्मं त्वां सूरजकणं तवं भवत्यां देव्यां शरणपङ्केरुवभवं शरणौ पङ्केरुये एवं ताभ्यां भवं विरिञ्चे ब्रह्म विरिञ्चि शब्दं इकारान्तं विरिञ्चि विरिञ्चिनम् इति अमरशेषे विधानतम् सचिन्नोनं सम्पादयन् भाण्डे कुर्वन्नित्यर्थं विरचयति विविधानं करोति लोकान् लोक्यन्तम् इति लोक स्थावरजङ्गमात्मकं प्रपञ्चम् इत्यर्थं यदा ऊर्ध्वलोका सप्तं पुरादय अधोलोका सप्तं अतलादय एवं चतुर्दशलोकान् अविकलं परस्परा संकीर्णयतां तदा यदा यावत् प्रलयमेषां वैकल्यं यथा न भवति तथा भवति पापेति रच्यति येनं पां सुकर्णं चतुर्दश लोकात्मकतया अवस्थितम् सौरी सूरस्य यदोरपत्यं सौरी बलभद्रं तेन शेषो लक्ष्यते शेषावतारत्वात् बलभद्रस्य यद्वा शृणाति हिनस्ति वसतीति सौरी सर्पराज शेष इति यावत् यदा सौरी विष्णु तथोक्तं चतुर्शक्त्यात्मकं शिशुमारान्मना विष्णु सप्तलोकानत स्थितान् दद्रे शेषतया लोकान् पुरादिनम् ऊर्ध्वस्थितानिति शेषपक्षे विशेषेवं विष्णु दक्षिणे विष्णुरेवाधिकारात् कथमपि कथं चीतं सहस्रेणं शिरसामं हरम् अन्तकाले प्रपञ्चं हरतीति हर सच्युद्यं संवेगं मर्दयित्वां यनं चतुर्दश भुवनात्मकतयाम् अवस्थितम् आदरजकणं भजते सेवते उपदीयतीत्यर्थं भासितोत्तोलनविधिम् भासितेनं यदुत्तोलनम् उपदेहनम् अंगरागकरणं तस्य विधि अनुष्ठानं तं तथोक्तम् अत्रिथं पदयोजन ये भगवती विरिञ्चि तव चरणपङ्केर्वभव तनीयासं पाशुं सञ्चिन्वन् लोकान् अविकलं विरचयति ये भगवती सौर्येण शिरासां सहस्रेण कथमपि भवति हे भगवती येन सचोद्यं हरवसिदोलनविधिं भजति अयं भावं ब्रह्म विष्णु महेश्वराणां प्रपञ्च विषय सृष्टि स्थिति लय कर्तृत्व भगवत्या पादाब्जे ऋणुमयी माया तमितिं तमेव पाशं कुशोति विद्यानामान्तं तिमिरमीरदीपनगरी जडानां चैतन्यस्तवक मकरन्दसुखीगरी दरिद्राणां चिन्तामणि गुणनिका जन्म जलदौ निमग्नानां द्रष्टां पुररिपु हास्यवती येषं पाशुम् अविद्यानाम् अविद्याम् आविष्टचित्तानाम् अज्ञानिनामित्यर्थं न तु अविद्यामानविद्यानाम् अविद्यायां भावरूपत्वम् असम् आदित्वाम् हत्स्य प्रत्यय अविद्यान्तम् अविद्या इति विद्वा अविद्याभीष्टचित्ता उपचारेण अविद्या इति तेषाम् अन्तस्तिमिरमयीरदीपनगरी अन्तस्तिमिरम् अन्तस्थितज्ञानम् अज्ञानस्य तिमिरतोरोपणम् आवरकत्व साम्यत यथा बाह्यपदार्थ न वृणोति तम तथा आन्तरपदार्थम् आत्मानम् आवृणोति अविद्या तस्यं तिमिरस्य मीरदीपनगरी मीर
पश्यं सूर्यस्य दीप समुद्रमध्ये उदयप्रदेशं तत्रं नगरी पतनं वासगृहमिति यावतं जडानां भूतानां दुर्मेधसाम् चैतन्यस्तव मकरन्दश्रुतिधरे चेतनैवं चैतन्यं स्वार्थे सेय चेतना नाम आत्मगत पदार्थ प्रबोधकारिणी चित्त विस्तार रूपा कांचन शक्ति तदेव स्तवक कल्पवृक्ष गुच्छं तस्य मकरन्द पुष्परस तस्य श्रुति श्रवणं निश्येनन्द तस्यं दरी प्रभा दरिद्राणां दीनानां चित्तमणि गुणानिकां चिन्तामणि रत्नविशेषस्य गुणनिकां गुणानां पीडनं समूह इति यावत् जन्म जलदौ जन्मैव संसार एवं जलधि समुद्र संसारे समुद्रत्वारोपणम् अपारत्वा सामान्यत तत्रं निमग्नानां नितरां मज्जनं रायित्येनं मग्नानां द्रष्टां स्पष्टं मुररिपुवरास्य गुरु नाम दैत्ये तस्य रिपु विष्णु अयं मुररिपु शब्दं विशेषणवाच्यापि विशेष्यं विष्णुदेवं कथयति शब्दं स्वभाव्येतं न चात्रं पङ्कजादि पदवतं शक्ति संकोचं द्रव्यवाचकत्वादस्येति तस्यं वरा अवतार विशेष तस्यं तथोक्तस्य भवति वर्तते अत्रेतं पदयोजना ये भगवती तव पादाब्जरेणुं येषम् अविद्यानाम् अन्तस्तिमीरमीरदीपनगरी जडानां चैतन्यस्तवक मकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिकां जन्मजलतौ निमग्नां मुररिपुवरास्य द्रष्टवती अत्र परिणाम अलंकार आरोप्यमाणस्य आरोपण विषयात्मतया स्थिते तथा च मंकक सूत्रम् आरोप्यमाणस्य प्रकृतोपयोगित्ये परिणामम् इति अस्य वार्तम् आरोप्यमाणस्य प्रकृतोपयोगित्वम् आरोप विषयात्मतयाम् निबन्धनामि वेति पुरायेणोक्तम् इति यदा उल्लेखकारं नगर्यादिरूपिणं पांसोरुल्लेखनात् रूपकं वा भवतु प्रकृतोपयोगी न विच्यतम् इति त्वन्ये पाणिभ्यां वयवरदो दैवतगणं त्वमेका नैवासि प्रकटितवरा विद्या विनया या त्रातुं तातुं बलमपि च वाञ्छा समाधिकं सर्वे लोकानां त्वयि चरणदेव त्वत्तं भवत्यां साकाशात् अन्यैतरं पाणिभ्यां हस्ताभ्याम् अभयवरदम् अभयं वयारायित्यं वयाश्राणामिति यावतं वरैष्टार्थं तौ ददातीति अभयवरद एकेनास्तेन वयद अन्येन वरद इत्यर्थम् दैवतगण देवता एवं दैवतानि विनयादित्वा स्वार्थिकां प्रत्ययां प्रकीर्तितो लिंगवचनान्यार्थे वर्तन्ते तथा चेतनैवं चैतन्यमेति तेषां गण इन्द्रादय आदित्यादय च गणदेवता त्वां भवति एका मुख्या एकसंख्या संख्यया वा नैवासि न भवस्येव प्रकटितवरा विद्या विनयनया प्रकटित प्रकाशित हस्ताभ्याम् इति शेषं वरम् इष्टार्थम् अवीत वयं भयातं त्राणं तयोरविनय
अभिव्यञ्जनं यस्याः सा तथोक्ता स्थाभ्याम् अभयवरप्रदानं सर्वदैव साधारणम् इति अस्याम् असाधारणम् अभयवरप्रदानप्रकारमां यातं त्रातुं संसाराद्रचितो दातुं फलं चितार्थानुरूपम् अपि च समुच्चये वाञ्छा समाधिकं वाञ्छाय कामनाय सम्यगधिकं कामितार्थं तदिकमित्यर्थं शरणार्ये लोकानां चतुर्दशभुवनानां भवत्यां ईशौदम् इत्यर्थम् इति सञ्चित्यर्थं तरणोपादो देवाकार अवधारणे निपुणो समर्थो अत्रितं पदयोजना हे भगवती लोकानां शरण्ये त्वदन्ये दैवतगणं पाणिभ्याम् अभयवरदम् एका त्वं पाणिभ्यां प्रकटित वरा विद्या विनया नैवासि इति सञ्चिन्ते तव तरणमेवं भयास्त्रातुं वाञ्छा समधिकं फलमपि च दातुं निपुणो अयं भावहस्ताभ्याम् अभयवरदानं सर्वसाधारणम् इति कृत्वा त्वच्चरणमेवं तादृशभयवरप्रदाने स्वयमेव व्यापृतो तस्थं कर्तव्यं हस्ताभ्याम् अभयवरप्रदानं प्रयोजनाभावातं सर्वसाधारण्ये प्रसंगात् लोकैकशरण्ये तु चेत्युपदेशेति अत्रं व्यतिरेकालङ्कार स्पष्टं वाक्यालिङ्गं काव्यलिङ्गालङ्कारोऽपि स्पष्टं योगाङ्गे भावेन शङ्कर स्तोमाराधे प्रणतजना सौभाग्यजननीं पुररिपुमपि शोभमनयति स्मरोऽपि त्वं नत्वा रतिनयनेन वपुषा मुनीनामप्यन्तं प्रभवति वीर्विष्णु त्वं भवति चक्ररूपिणी विद्यारूपिणीं च आराध्यं पूजयित्वां जपयित्वां ध्यात्वां च अतएव त्रिपुरसुन्दरी प्रस्तारवेदेषु एकस्य प्रस्तार ऋषि विष्णु ऋषीणां वेदस्थितो मन्त्रो येन दृष्ट स इति अतएवाहु दर्शनात् ऋषि इति इयं पञ्चदशाक्षरी विद्या ऋग्वेदे आम्नता चत्वारयि बिभ्रति क्षेमयन्तम् इत्यादौ न चात्रं विकारत्रय निर्लेखात्रयस्यैव श्रुतत्वाद् इति वाच्यम् षोडशकलात्मकस्य श्रीबीजस्य गुरुसम्प्रदाय वसति विज्ञेयस्य स्थितत्वात् तदृणाविकाराणां सिद्धे मूलविद्यायां वेदस्थितत्वं सिद्धिम् केचित्तु कुलसमयाचारा न विज्ञं चत्वारयि विव्रति क्षेमयन्तम् इति श्रुति बोधिता चत्वारं इकारेण सार्धं लेखात्रयमित्याहो तन्नं विकारस्य इत्याकाराक्तेरयुक्तत्वात् विद्यायां षोडशवर्णात्मकत्वात् षोडशवर्णात्मकत्वं च षोडशनित्या प्रकृतिभूतत्वात् मूलविद्यायां एतच्च चतुष्षष्ट्यां तन्त्रे इति शिवशक्तिकामम् इति च श्लोकद्वय व्याख्यानावसरे निपुणतरमुपवादं येष्यं किञ्चास्य मन्त्रस्य वेदमूलत्वं संज्ञानानुमानेन इयं भावसर्गा इत्येन वाक्येन च प्रतिपाद्यम् इति वच्यते। प्रकृतिमनुसरां प्रणतजन सौभाग्यजननीं प्रकर्षेण ता प्रणता कायिक वाचिक मानसिक नमस्कारावन्तं
जनां भक्तलोकां तेषां सौभाग्यस्य जननी प्रसवित्री तां पुरा पूर्वनारी कान्ता भूत्वा नारीरूपं धृत्वा पुररिपुं त्रिपुरान्तकम् अपि शब्दं जितेन्द्रियत्वं सम्भावयति क्षोभं मनोविकारम् अनयतं नयति स्म गति बुद्धि इत्यादि सूत्रेण विकर्मत्वं स्मरेपि मन्मथोऽपि अपि शब्दं विष्णुधर्मं समुच्चिनोति यथा विष्णुर्भवन् मन्त्रस्य ऋषि एवं स्मरोऽपि भवति नत्वा शरणमुपगम्यं श्रीचक्रं सम्यगभ्यर्च्य तन्मूलविद्यायां सम्यगभ्यस्य तु प्रभावापन्न सत्यम् नयनगेयनं रते सुपत्न्या नयनाभ्यां लेन लेयनारेणं रति नयनैक दृश्येनेत्यर्थ यदा रतिनामम् अतिसुन्दरी तस्या नयनपेनम् इत्यादि सौन्दर्य कामदेशेते वंशादेनं मुनीनां जितेन्द्रियाणाम् अपि शब्दं संभावनायाम् अन्तरङ्गे चित्तवृत्तो प्रभवति समर्थ हि प्रसिद्धो मोहाय शब्दादि विषया वाञ्छोत्पादनाय महात्मानाम् अत्रेथं पदयोजना ये भगवती प्रणत जनसौभाग्य जननीं त्वां हरिराराध्ये पुरा नारी भूत्वा पुररिपुमपि शोभमनयतम् स्मरोऽपि त्वां न त्वां प्रतिनयन व्ययेन पपुषा महन्ता मुनिनाम पर्यन्तो मोहाय भवति पुरा किल नारायणं त्रिरूपधारी कनकस्वामिनीं प्रलोभ्यम् अवदीति तादृशं त्रिरूपं शम्भूनां प्रार्थितस्तसनं तस्मै दर्शयित्वा तं व्यामोहाय मासेति कथा अनुसन्धेयां मन्मथोऽपि सकलमुनि मनसं क्षोभं कुर्वाणं प्रवर्ति यतच्च वामकेश्वरमातन्त्री ततो सत्यां निरूपितम्। श्री त्रिपुरा सुंदरी की जय।